ॐ नमो भैरवदेवाय कालकालविभेदिने भक्तरक्षणदीनबन्धो कृपां कुरु महाप्रभो। रक्तवर्णं महावीरं त्रिनेत्रं शूलधारिणं पापहारं भयहरं भैरवं प्रणमाम्यहम्। अज्ञानतिमिरन्नाश ज्ञानदीपं प्रदर्शय कृपया मे सदा नाथ भैरवाय नमो नमः। श्मशानवासीनं देवं व्यालयज्ञोपवीतिनं डमरुध्वनिनादेन दिशो नादयतं प्रभुं। भूतप्रेतपिशाचानां नाशनं कालरूपिणं सर्वरोगहरं देवं भैरवं प्रणमाम्यहम्। नित्यं क्रोधसमायुक्तं करालं करुणाकरं भक्तेषु सौम्यरूपं च शरणं ते व्रजाम्यहम्। यस्य स्मरणमात्रेण नश्यन्ति विघ्नराशयः दुर्भाग्यदोषशमनं भैरवं प्रणमाम्यहम्। राजभयचोरभयाग्रहभयविनाशनम् अकालमृत्युहरणं भैरवं प्रणमाम्यहम्। धर्ममार्गप्रदातारं सत्यज्ञानस्वरूपिणं मोक्षद्वारप्रदं देवं भैरवं प्रणमाम्यहम्। इष्टसिद्धिं वरं पुत्रं धनधान्यसमृद्धिदं भक्ताभीष्टफलदं भैरवं प्रणमाम्यहम्। एतत् स्तोत्रं पठेन्नित्यं श्रद्धया भक्तिसंयुतः भैरवस्य कृपां प्राप्य स सुखी भवति ध्रुवम्।